हयग्रीवमहासुरेण षष्ठान्तराध्योध्यतकाण्डकल्पे निद्रोन्मुख ब्रह्ममुखाकृतेषु वेदेष्वदित्स किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलादिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यताः कश्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीदस्ततस्त्वं मुनिनापयोधिं पृष्टोन्मुना कल्पदि दृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिणि उद्घूर्णमान शरणं ययौ त्वाम् धरां त्वदादेशकरीम् अवाप्तां नवरूपिणीम् आरुरुहुस्तदा ते तत्कम्बकं प्रेषु च तेषु भूयः त्वमम्बुदे आविरभूर्महीयान् जशाकृतिं योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्ट मुनयस्त्वदुक्त्या स्वतुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं च उपदिशन् आचार्यैः कल्पावतौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वदाख्यं मनुमाददानः क्रोधात् हयग्रीवमभिद्रुतो भो स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्जये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः श्री गुरुवायूरप्प शरणम्।